अस्तु मान्यः सर्वेभ्यः नमस्कारः। नमस्कारः महोदय। मङ्गलाचरणपूर्वकम् अद्यतनकक्षायाः आरम्भं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। नमः परमात्मने नमः सर्वेभ्यः भवद्भ्यः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गम् अर्थात् प्रथमं वर्गमेव पठन्तः स्मः। अस्य वर्गस्य नवदशः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तत्र ऊनचत्वारिंशत् विष्णोः यानि नामानि पठ्यमानानि सन्ति तेषु नामसु तत्र कानिचन नामानि गते पाठे पद्येन एकेन पठितानि व्याकरणव्युत्पत्तिविचारसहितानि। तत्र उपेन्द्र इन्द्रावरजश्चक्रपाणिश्चतुर्भुजः पद्मनाभो मधुरिपुः वासुदेवस्त्रिविक्रमः इति पद्यमेकं पठितम्। अद्य अग्रिमं पद्यं पठामः। सति सम्भवे पद्यार्धम् इतोपि भवति, अ, तस्यापि अर्थचिन्तनं करिष्यामः। अन्यथा एकं पद्यं तु अवश्यं सव्युत्पत्तिकं पठामः। देवकीनन्दनः शौरिः देवकीनन्दनः शौरिः श्रीपतिः श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरधोक्षजः विश्वम्भरः कैटभजित् विधुः श्रीवत्सलाञ्छनः इति पश्यामः। एतं सार्धैकं पद्यं पठामः। अपि च एतेन पद्येन अस्माकम् अमरकोशस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 20 पाठः अपि आरब्धः भवति, अथवा 20तमः पाठः अपि आरब्धः भवति। क्षणम्। आम्। तत्र अहं फलकं दर्शयामि, फलके पुस्तकं दर्शयामि। तर्हि प्रथमः शब्दः देवकी नन्दनः एषः। सम्यक्। अत्र पश्यन्तु किमुक्तं व्याख्यात्रा देवक्याः नन्दनः इति अस्ति। षष्ठी तत्पुरुषसमासः अत्र भवति। देवकी काचित् प्रसिद्धः अस्ति, श्रीकृष्णस्य माता, तस्याः एषः नन्दनः। नन्दनः अर्थात् पुत्रः इति। तत्र देवकी इति शब्दविषये अपि व्याख्याता किञ्चित् कथयन् अस्ति। देवकी इति शब्दस्य मूले अपि यः शब्दः अस्ति सः अस्ति देवक इति शब्दः। देवक इति शब्दस्य मूले अपि देव इति शब्दः अस्ति। देव इति शब्दस्य मूले अपि दिव इति धातुः भवति। दिवधातुः अच् प्रत्ययं कृत्वा देवशब्दः सिद्धः भवति। देवशब्दात् स्वार्थे कप्रत्ययं कृत्वा देवकशब्दः साधयितुं शक्यते।
दिवशब्दात् अच् प्रत्ययः तु नन्दिग्रहि पचादिभ्यः ल्युणिन्य च इत्यनेन न कर्तुं शक्यते। देवशब्दः साधयितुं शक्यते लघुपदगुणं कृत्वा, अर्थात् इकारस्य स्थाने एकारं कृत्वा। एवमेव कप्रत्ययः सर्वप्रातिपदिकेभ्यः स्वार्थे कप्रत्ययः वक्तव्यः इति वार्तिकमपि अस्ति। अतः नाम यथा बालः एव बालकः तद्वत् देवः एव देवकः इति भवितुमर्हति। देवकः तत्र कल्पद्रुमे इतोपि यदि पश्यामः यदुवंशीयराजविशेषः इत्युक्तमस्ति। नाम यदुवंशे जातः कश्चन राजा देवकः, तर्हि तस्य या कन्या सा देवकी अस्ति। तत्र कथयति देवकशब्दस्य तदपत्ये, नाम तस्य अपत्यम् इत्यर्थे लक्षणया वृत्तौ, लक्षणावृत्तिं पुरस्कृत्य पुंयोगादाख्यायाम् इति ङीष्। नाम देवकशब्दात् अत्र देवकस्य अपत्यम् इति अर्थे अ, यथा द्रुपद एतस्य पुत्री द्रौपदी, अ, एवं रीत्या वदन्ति खलु, तद्वत् देवकशब्दस्य देवकी इति शब्दः सिद्धः भवति। तत्र किं वक्तव्यं, पुंयोगादाख्यायाम् इत्यनेन ङीष् इति प्रत्ययः वक्तव्यः। स्त्रीप्रत्ययप्रकरणे सिद्धान्तकौमुद्याम् अथवा काशिकायां भवद्भिः पुंयोगादाख्यायाम् इति एतत् सूत्रं सविस्तरं पठितम् अस्ति यदि, तर्हि भवतां कृते अतीव उपयोगी विचारमत्र उक्तवान् अस्ति व्याख्याता। किं कथयति, न हि तत्र दाम्पत्यलक्षणः एव पुंयोगः। अर्थात् पुंयोगादाख्यायाम् इत्यत्र गोपस्य पत्नी गोपी, रामस्य पत्नी रामी, कृष्णस्य पत्नी कृष्णी, एवं तस्य पत्नी इति एतादृशः एव पुंयोगः विवक्षितः अस्ति इति न, अपि तु जन्यत्वाद्यपि, नाम जन्यजनकभावसम्बन्धे यः पुंयोगः भवति तादृशः पुंयोगः अपि तत्र अस्ति इति हरदत्तादयः, नाम काशिकाग्रन्थस्य व्याख्यातारः हरदत्तादयः प्राचीनवैयाकरणाः तत्र प्रतिपादयन्ति। एवं प्रतिपादनं पुरस्कृत्य ते वाङ्मये भारतादिषु रामायणादिषु केकयी इत्यादीन् प्रयोगान् अपि साधयन्ति। भट्टिना प्रयोगः कृतः अस्ति केकयी भट्टिकाव्ये। एवं रेवती रमणोऽपि, हा, रेवत्याः रमणः रेवती इत्यपि दीर्घ ईकारान्तः शब्दः तैः साध्यते। समीचीनम्। हा, यदि पुंयोगादाख्यायाम् इत्यत्र भवतां परिचयः नास्ति, तत्सूत्रं सम्यक्तया कौमुद्यां न विचारितमस्ति, तस्य अर्थम् उदाहरणम् इत्यादिकम् अस्माभिः न दृष्टं, तर्हि चिन्ता नास्ति। अधुना अत्र बुद्धिः करणीया इति नास्ति। भवन्तः एतावदपि यदि अवगच्छन्ति देवक्याः नन्दनः देवकी नन्दनः, तावदपि पर्याप्तं भवति। देवकी कृष्णमाता नन्दयति इति नन्दनः, नन्दिग्रहि पचादिभ्यः ल्युणिन्यचः इत्यनेन नन्द इति नदी इति धातोः नुमागमः भवति, नन्द इति अवशिष्यते। नन्दधातोः ल्युट् प्रत्ययं कृत्वा नन्दनः इति शब्दः सिद्धः भवति, साधयितुं शक्यते इति अत्र विशेषः। समीचीनम्। हा, तर्हि एषः देवकीनन्दन इति शब्दे विशेषः। अणि अपि साधे, अणि तु दैवकी इति स्यात्, नाम आदिवृद्धिरपि स्यात्। तस्यापत्यमित्यर्थे अण् इति प्रत्ययः अपि भवति, तथा चेत् दैवकी इति स्यात्। तथा चेत् यथा तत्र उभयविधमपि शब्दं वयं द्विविधमत्र श्रोतुं शक्नुमः वाङ्मये, दैवकी देवकी च इति द्विरूपकोशः कस्मिंश्चित् कोशे एवं दृश्यते। भवतु, सन्ति शास्त्रीयाः विचाराः, ते एतावत्तु अवगतं स्यात्। देवक्याः नन्दनः देवकी नन्दनः, सः कः, विष्णुः कृष्णः इति। समीचीनम्। अग्रे
अत्र अग्रे इतोपि केचन विचाराः सन्ति, यथा देवकान् आचष्टे इति णिदन्तात् अच इः इः इ प्रत्ययः भवति, ततः ङीष् भवति इति, देवकस्यापत्यम् इति अत इय इत्यादिकं कृत्वापि सिद्ध्यति। बहु किमपि अस्ति अत्र। मुकुटाचार्यः अपि विशिष्टां व्युत्पत्तिं कथयति, तस्यापि अत्र उद्धरणं दत्तवान् अस्ति भानुजीदीक्षितमहोदयः। एषः रामाश्रमी व्याख्यायाः कर्ता। भवतु। इदानीम् अग्रे अग्रिमः शब्दः शौरिः इति अस्ति। तद्विषये पश्यामः। कथयति शूरस्य अपत्यम्, अपत्यं नाम सन्ततिः, शूरस्य अपत्यं तद्वंशजत्वात् इति। नाम शूरस्य अपत्यं शौरिः भवति। यतः तत्र वृष्णिवंशे कश्चन जातः, तस्य नाम शूरः, तस्य अपत्यपरम्परायाम् एषः अपि भवति। अतः तत्र बाह्वादिभ्यश्च इत्यनेन इञ प्रत्ययः भवति। अत्र पश्यन्तु, वृष्णित्वेपि नाम वृष्णिवंशः अपि उच्यते खलु, यदुवंशः। अतः शूर इति शब्दात् तत्र बाह्वादिभ्यश्च इति इञ प्रत्ययः भवति। शूर इञ तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः भवति। शौर इञ इञ एतस्य इ अवशिष्यते। यस्येति चैत्यनेन रेफोत्तरवर्तिनः अकारस्य लोपः भवति। शौर इ शौरि विभक्तिकार्ये कृते शौरिः इति प्रयोगः अत्र सिद्धः भवति। सूरो यादवे दन्त्यवान् इति माधवी। यादवार्थे यदुवंशार्थे यथा शूरशब्दः तालव्यादिः प्रयुज्यते खलु, अत्र शूरस्य अपत्यमिति उक्तं खलु, तद्वत् तत्र सूरशब्दः अपि दृश्यते इति। माधवी काचित् स्यात् विदुषी, अथवा माधवी किं स्यात् इति द्रष्टव्यम्। अतः सौरिः इत्यपि समाने एव अर्थे उदाहरणं भवति। शौरिः सौरिः इति शब्दद्वयमपि विष्णोः अर्थे प्रयुज्यते। शूरशब्दः कश्चन यदुवंशे जातः, तस्य अपत्यम् अथवा तस्य अपत्यपरम्परायां कदाचित् कृष्णस्य पितुः एव साक्षात् नामान्तरं शूरः स्यात् इत्यपि द्रष्टव्यम्। परन्तु यदुवंशीयः अथवा वृष्णिवंशीयः तु कश्चन अस्ति एव, अतः शौरी इति प्रयोगः सिद्धः भवति। सम्यक्। अग्रे पश्यामः। माधवीय धातुवृत्तिः किमपि अस्ति? सा तु माधवीय धातुवृत्तिः माधवेन रचिता, अस्तु। अथवा माधवीय चार्येण कृता माधवीया धातुवृत्तिः सा। अत्र तु माधवीय इति नास्ति खलु, अत्र तु माधवी इति अस्ति, ईकारान्तता अस्ति। अस्तु। अतः द्रष्टव्यम् अस्मिन् विषये। माधवी एषा का, अहं न जानामि, परिशीलनीयं कदाचित् इतोपि क्वचित् प्रसङ्गवशात् ज्ञायेत, अथवा अन्तर्जालादिषु द्रष्टव्यं स्यात्। अग्रिमः शब्दः श्रीपतिः इति। तस्य पश्यन्तु विग्रहम्। श्रियः पतिः तावदेव। श्रीपतिर्विष्णु भूपयोः, भूपार्थे अपि भवति, भूपः अर्थात् राजा। श्रियः पतिः श्रीपतिः इति भवति। श्रीः लक्ष्मीः भवति, अर्थात् विष्णोः पत्नी भवति। श्री श्रिय सेवायां तस्य श्री इति अवशिष्यते, ततः क्विप् प्रत्ययः भवति। धातोः दीर्घः च भवति। सम्यक्। अतः तत्र श्री इति शब्दः सिद्धः भवति। तत्र क्विप् वचि प्रच्छि इत्यादि उणादिसूत्रम् अस्ति, सुदीर्घं सूत्रं, तेन अत्र क्विप् प्रत्ययः तस्य दीर्घादेशः च भवति इति। रेखाविन्यासः केन क्रियते? इस रेखा को हटाइए भैया, एक क्षणम्। एतत् कुतः क्लोस् भवति स्म? केनापि सूचितमासीत्। मोर् मध्ये एनोटेशन् रिमूव् कर्तुं शक्नोति। 3 डॉट्स् प्रति गत्वा डिसेबल एनोटेशन फॉर अदर्स, यस। एकक्षणम्, इदानीं
स्क्रीन् पुनः शेर् करोमि चेत् नागच्छेत् कदाचित्। गतं गतं पापं गतं दुःखम्। अस्तु अस्तु, अग्रे तर्हि श्रीपतिः। पतिः शब्दः तु पूर्वम् अस्माभिः बहुवारं साधितः। पाधातोः औणादिके डति प्रत्यये कृते पतिशब्दः सिद्धः भवति। पतिः नाम रक्षकः, रक्षां करोति यः सः। अयोध्यापतिः, सीतापतिः, पार्वतीपतिः, राष्ट्रपतिः, बहुषु अर्थेषु पतिशब्दः प्रयुज्यते। यः कोऽपि रक्षकः सः पतिः भवितुम् अर्हति। कुलपतिः एवं प्रयुज्यते खलु। अग्रे अस्ति पुरुषेषु उत्तमः। अग्रिमः शब्दः अत्र अवलोक्यते खलु वर्ड फाइल् मध्ये, पुरुषोत्तमः। तर्हि तस्य अस्य विग्रहः कृतः अस्ति पुरुषेषु उत्तमः। पुरुषेषु उत्तमः अथवा पुरुषाणाम् उत्तमः अथवा पुरुषेभ्यः उत्तमः। कतिदः विग्रहाः भवन्ति पश्यन्तु। पुरुषेषु उत्तमः अपि पुरुषोत्तमः भवति। पुरुषाणां मध्ये यः उत्तमः अथवा पुरुषाणां यः उत्तमः सः अपि उत्तमः भवितुमर्हति। पुनश्च पुरुषेभ्यः यः उत्तमः सः अपि पुरुषोत्तमः भवितुम् अर्हति। उत्तमश्चासौ पुरुषश्च इति यदि विवक्षा तर्हि तु उत्तमपुरुषः कर्मधारयः यदि विवक्षिताः तदा तु उत्तमशब्दस्य पूर्वनिपातः भविष्यति। अतः विशेषणं विशेषेण बहुलम् इत्यनेन यदि समासः कृतः तर्हि विशेषणस्य पूर्वनिपातः भवति। समीचीनम्। परन्तु अत्र अत एव कर्मधारयः नाश्रीयते। अत एव अत्र पुरुषेषु यः उत्तमः, पुरुषाणां यः कश्चन जनः उत्तमः अथवा सर्वेभ्यः पुरुषेभ्यः एषः उत्तमः अस्ति, एवं रीत्या तत्र विग्रहः क्रियते। आं महोदय वदतु। पुरुषाणाम् उत्तमः भवति वा? पुरुषेषु उत्तमः एव भवति किल, निर्धारणे समासः न भवति। अतः निर्धारणे निर्धारणषष्ठी न एषा, एषा सम्बन्धषष्ठी मन्तव्या। एवं पुरुषाणाम् उत्तमः इत्युक्ते सम्बन्धषष्ठी तु समासम् अर्हति, हा निर्धारणषष्ठी समासं नार्हति। अस्तु। तर्हि अत्र सम्बन्धः कः? सम्बन्धः तु अनन्तः। ये पुरुषाः सन्ति अस्मादृशाः सामान्याः तेषां कृते तेषां स्वकीयः कश्चन जनः आराध्यरूपः, ईश्वररूपः, राजरूपः, दशरथपुत्ररूपः अथवा श्रीकृष्णरूपः, विष्णुरूपः यः अस्ति तैः सह तेषां भक्तानां उपासकोपास्यभावसम्बन्धः। सम्बन्धः बहवः श्रुताः स्युः खलु भवद्भिः। आम् आम् जनकभावसम्बन्धः, प्रकृतिविभावसम्बन्धः, अवयवभावसम्बन्धः अवयवावयविभावसम्बन्धः, एवमेव भाष्यकारेण शताधिकाः सम्बन्धाः प्रयुक्ताः वर्तन्ते, उक्ताः सन्ति, षष्ठ्याः। ततो तावन्त एव न, ततोपि अधिकाः भवन्ति। यथा अधुनैव मया अत्र सम्बन्धः प्रतिपादितः कः? उपास्योपासकभावसम्बन्धः। अतः ये पुरुषाः अस्तु सन्ति अस्तु उपासकाः तेषाम् उपास्यः सः। अतः अत्र एतादृशसम्बन्धे गम्यमाने सम्बन्धे षष्ठी कल्पनीय। सम्बन्धे षष्ठी चेत् तर्हि तु समासः भवति। निर्धारणषष्ठी तु न समस्यते, अतः निर्धारणषष्ठीं न वदामः। आम्, पुरुषेषु उत्तमः इत्यत्र निर्धारणसप्तमी तु वक्तुं शक्यते, वक्तुं शक्यते, तत्र वक्तुं यतः शक्यते। निर्धारणसप्तम्याः समासनिषेधः नास्ति। सत्यम्, अवगतम्। एवं समन्वयनं क्रियते तादृशेषु स्थलेषु। अस्तु, अग्रे किमस्ति? अग्रे तदस्ति खलु वनमाली, वनमाली। एवं खलु। अतः वनमाली शब्दविषये पश्यामः। अत्रापि रुचिकरी व्युत्पत्तिः अस्ति, पश्यन्तु। आपादपद्मं या माला सा वनमाला इति मता। या माला वनमालेति मता इति कलिङ्गः, कलिङ्गकोशकारः तथा कथयति। नाम कण्ठे माला या अस्माभिः ध्रियते अथवा धार्यते सा कण्ठदेशादारभ्य
आपद्म आपादपद्मं गच्छति नाम पादपद्मं नाम चरणकमलं पादं यावत् या माला गच्छति तावत् सुदीर्घा माला भवति सा इति भावः हा? तादृशी माला वनमाला इत्युच्यते सम्यक् सा अस्य अस्ति नाम तादृशी सा माला अस्य अस्ति कस्य विष्णोः विष्णोः चित्राणि यदि पश्यामः कृष्णस्य चित्राणि यदि पश्यामः सुदीर्घा माला भवति तस्य कण्ठे उपरिष्टात् अधः यावत् हा? अद्यत्वे एतादृशाः वनमालिनः नेतारः अपि भवन्ति यदा तेषाम् एतद् तेषां दलं जयं प्राप्नोति पार्टी जयं प्राप्नोति तदा तेषां भक्ताः आगत्य सुदीर्घमाला सा तु पादपद्मं किं पादपद्मादपि अग्रे बहु दीर्घः भवति हम्म। यदि व्युत्पत्तिगतः अर्थः एवं नाम अन्येषु अपि यदि अन्वयः करणीयः तर्हि सर्वेपि अत्र अन्तर्भवितुमर्हन्ति अन्यथा विष्णुः वनमाली आं वदतु महोदय, तत्र पापादपद्मं या माला वनमाली इति सा मता इत्युक्ते किमस्ति? सा वनमाला मता नाम सा वनमाला मन्यते मन्यते। ओके, अस्तु अस्तु। अर्थात् उच्यते अर्थात् अवगन्तव्या इति भावः अस्तु अस्तु। इत्यस्ति अपि च वनमाला इत्यत्र शब्दद्वयं भवति वन इति एकम् अस्ति माला इति च अपरम् अस्ति वन इति शब्दस्य प्रकृतिप्रत्ययं पश्यामश्चेत् वनधातोः घ प्रत्ययं कृत्वा पुंसंज्ञायां घ प्रायेण इत्यनेन घ प्रत्ययं कृत्वा वनशब्दः सिद्धः भवति घ इत्यस्य अ इति अवशिष्यते अपि च माला इति शब्दः प्रायः उणादिसूत्रेषु निपात्यते इति स्मरामि तथा द्रष्टव्यम् आम् ऋज्रेन्द्राग्रवज्र इत्यादि उणादिसूत्रे मा धातोः रन् प्रत्यये पुनः तेनैव सूत्रेण तस्य लत्वमपि भवति माल अजाते तष्टाप् टाप् भवति माला अथवा मां लाति माम् अर्थात् शोभां मा अर्थात् शोभा तां शोभां लाति अर्थात् आददाति ददाति या सा माला एवं रीत्या बहवः अर्थाः बहुविधरीत्या व्युत्पत्तयः वक्तुं शक्यन्ते तर्हि वनमाला अस्य अस्ति वनमाला इति शब्दात् व्रीह्यादिभ्यश्च इति एकं सूत्रमस्ति तेन इनि प्रत्ययः भवति एषः इनि एषः इनिः मतुबर्थकः तदस्यास्त्यस्मिन् इति मतुपि इति अर्थे भवति एषः इनि अतः वनमाला शब्दात् इनि प्रत्यये वनमाला इन् यस्य चैतन्येन आकारस्य लोपे वनमाल इन् वनमालिन् इति जाते ततः तदेव वनमालिन्सु सौ चैतन्येन उपधः दीर्घः वनमालीनसु सुलोपः न लोपः हा? वनमाली वनमालिनौ वनमालिनः एवं रूपाणि भवन्ति अपरः अपि महोदय, कश्चन एकः प्रश्नः अस्ति। आं वदतु महोदय वन इत्यस्य व्युत्पत्ति भवान् उक्तवान्, तर्हि पुनः एकवारं वदति वा महोदय? आं तदेव यदि भवती एतत् कल्पद्रुमं पश्येत् तत्र उक्तमस्ति वन्यते सेव्यते ओके। वनसेवने स्यात् धातुः कश्चन वन्यते अर्थात् सेव्यते यत् तत् वनम् अत्र वनशब्दात् पुंससंज्ञायां घः प्रायेण घ प्रत्ययः भवति वन् घ घ एतस्य अ अवशिष्यते वन् अ वन ततः विभक्तिकार्ये कृते वनम् इति रूपं सिद्धं भवति स्पष्टम् अस्तु महोदय। आम्। वनमाली इत्यस्य अपरापि व्युत्पत्तिः काचित् उच्यते वनं मलितुं शीलम् अस्य मलितुं नाम धर्तुम् अथवा धारयितुं मलधारणे तर्हि वन इति कर्मणि उपपदे मलधातोः सुपि सुपि अर्थात् सुप्यजातोर्णिनिस्ताच्छिलेतेन णिनि प्रत्ययः भवति तस्य इन् अवशिष्यते तर्हि वन मल इन् अस्यां स्थितौ किमस्ति तत् अत उपधायाः इत्यनेन उपधा दीर्घः वन माल इन् वनमालिन् ततः सुप्रत्यये यथा पूर्वं विभक्तिकार्यं दर्शितं तद्वत् वनमाली वनमालिनौ वनमालिनः एवं रूपाणि सिद्धानि भवन्ति सम्यक् अग्रे अस्ति बलिध्वंसी एतत् पश्यामः बलिध्वंसी एतद् विषये किं कथयति पश्यन्तु
आम् हा बलिम् असुरं बलि बलि इत्याख्यः एकः असुरः जातः प्रसिद्धः कुख्यातः विख्यातो वा ध्वंसितुं शीलम् अस्य समीचीनम् अत्र सुप्यजातो णिनिस्ताच्छील्ये इत्यनेन तच्छीलार्थकः णिनि प्रत्ययः उच्यते समग्रं सूत्रं कथं भवति सुप्यजातो णिनिस्ताच्छील्ये नाम क्षन्तव्यं बलिं ध्वंसितुम् अस्य शीलं नाम स्वभावः अस्ति तादृशः एषः भवति अपि च बलिशब्दः तु बल दाने इति धातोः सर्वधातुभ्यः इन् इति औणादिके इन् प्रत्यये कृते सिद्ध्यति बल्यते दीयते इति बलिः अतः बलधातोः इन् प्रत्यय इन् प्रत्यय औणादिके इन् प्रत्यये कृते सर्वधातुभ्यः इन् प्रत्यये कृते बलिशब्दः सिद्धः भवति अतः बल अत्र उपपदे ध्वंसधातोः सुप्यजातो णिनिस्ताच्छीले इत्यनेन णिनि प्रत्ययः भवति बलि ध्वंस ध्वंस इन् बलि ध्वंस इन् सम्यक् उपधा वृद्धिः तु न भवति यतः उपधायाम् अत्र अकारः एव नास्ति एवं खलु अतः उपधा इत्यनेन वृद्धिः न सम्भवति यतः उपधा कः अस्ति ध्वंस इत्यत्र अनुस्वारः सकारात् पूर्वं कः अस्ति अनुस्वारः अतः उपधा प्रसङ्गः नास्ति अतः बलि ध्वंस इन् बलि ध्वंसिन् ततः नकारान्त पुल्लिङ्गवत् रूपाणि भवन्ति बलिध्वंसी बलिध्वंसिनौ बलिध्वंसिनः एवम् अपरः अपि प्रकारः उच्यते बलिना पूजादिना विद्यां ध्वंसितुं शीलम् अस्य इति बलिध्वंसी एवमपि अत्र व्युत्पत्तिः उच्यमाना अस्ति परन्तु ध्वंसशब्दस्य अन्येपि तर्हि अर्थाः भवेयुरेव एवं खलु विद्यां ध्वंसितुं न विद्यायाः ध्वंसः नाम कोऽर्थः ध्वंसशब्दस्य तु नाशः इति अर्थः भवति तर्हि कथं विद्यायाः नाशं कथं कुर्यात् सः का विवक्षा स्यात् अत्र बलिना पूजादिना विद्यां ध्वंसितुं बलिशब्दस्य पशुबलिः इत्येव अर्थः न बलिशब्दस्य उत्तमः अर्थः भवति पूजा इति अर्थः भवति तर्हि विद्यां ध्वंसितुम् एकक्षणं ध्वंसधातोः अन्येपि कति अर्थाः भवन्ति वा इति द्रष्टव्यम् ध्वंस ध्वंसु प्रायः सौत्रः धातुः अस्ति वा इति पश्यामः हाँ गिरना खिसना अधः पतन होना जाना डाउन ड्रॉप स्प्लिट एंड जाना अस्तु न ज्ञायते कया विवक्षया अत्र क्षणमेकम् आम् क्षन्तव्यः कया विवक्षया एषा व्युत्पत्तिः उक्ता इति समन्वयनं द्रष्टव्यमान्यः क्षणमेकम् एवं खलु नाम बलिना अर्थात् पूजादिना विद्यां ध्वंसितुं यद्यपि विद्यां तीर्त्वा अमृतम् अश्नुते अविद्यां तीर्त्वा अमृतम् अश्नुते इति उभयथा तत्र लिखितम् अस्ति उपनिषदि अत्र विवक्षा का इति तु द्रष्टव्यम् अन्यः अस्तु भवतां समन्वयेन प्रकारः कश्चन बुध्येत यदि तर्हि सूचयन्तु अन्यथा अग्रे गच्छामः सद्यः नाम विद्याशब्देन अत्र किं विवक्षितम् अथवा बलिना पूजादिना अत्र शिरोरेखा एका एव करणीया एवं रीत्या एवं खलु पूजादिना प्लस् अविद्या सवर्णदीर्घः अङ्गीकरणीयः बलिना पूजादिना अविद्यां ध्वंसितुं शीलं यस्य सः बलिध्वंसी यथा कथञ्चित् बलिध्वंसिन् इति शब्दे कस्य ध्वंसः इति तु न उच्यते खलु न वा विद्यायाः अविद्यायाः ज्ञानस्य अज्ञानस्य दुष्टस्य सज्जनस्य इति तु न उक्तं खलु अतः वयम् अविद्याम् इति कुर्मः यदि विद्याम् इत्येव अस्ति तर्हि तु तत्र द्रष्टव्यम्
का तत्र विवक्षा अन्यस्मिन् कोशे अविद्या इति दत्तं महोदय। अस्ति वा? तेजादिना अविद्यां ध्वंसयितुम्। एवं वा? कस्मिन् कोशे? आम् आम् तत्र कोशाडट् इति अस्ति। तर्हि अत्र तथैव स्यात् अहं चिन्तयामि। बलिना पूजया अविद्यां ध्वंसयितुं शीलमस्य अस्ति इति वा? तर्हि अत्र अवग्रहः स्थापनीयः। एवं नाम सवर्णदीर्घः अस्ति इति। अविद्याम् अस्तु। अग्रिमः शब्दः कंसाराति। विद्यां तु न भवति किल, तदेव विद्यामेव विद्यायाः भवति। ध्वंसः तु न युज्यते। उट्टङ्कणदोषः प्रायः तत्र। भवितुमर्हति भवितुमर्हति। अग्रे अस्ति कंसारातिः। तत्र क्लेशः एव नास्ति। पश्यन्तु, कंसस्य आरातिः तावदेव। कंसः नाम आराति नाम शत्रुः। कंसः तु दुष्टः प्रसिद्धः अस्ति, राक्षसः अथवा तत्र दुष्टस्वभावयुक्तः जनः। अतः अत्र षष्ठी तत्पुरुषसमासः ग्राह्यः, अस्य च अर्थः अवगन्तव्यः समासेन। तर्हि कंसशब्दस्यापि व्युत्पत्तिः विशिष्टा उच्यते। यद्यपि अत्रापि अग्रे आगच्छेत्, कल्पद्रुमं पश्यन्ति चेत् कामयति पित्रादिबन्धुवर्गान् अभिभूय पापात्मकं राज्यविषयादिभोगं यः सः कंसः। नाम पापात्मकं पापरूपं राज्यभोगम् अन्यायेन मार्गेण अधर्ममार्गेण यः कामयते सः कंसः भवति। कं धातोः सप् प्रत्ययः अत्र भवति, औणादिकः। अथवा तदस्ति खलु बभयुस्तितु यशः। एकं सूत्रं विस्मरन् अस्मि, पश्यन्तु। तस्य एकदेशं स्मरन् अस्मि। बभ न सूत्रों में जाके देखते। ब भ भ ये देखो, स्मरणं किञ्चित् जातं। कंशंभ्यां बभयुस्तितुतयसः। कंशंभ्यां बभयुस्तितुतयसः। कः अर्थः? कंशम् इति मकारान्तात् ताभ्यां ब भ युस्ति तु यस। न ये नहीं बनी बात, यहाँ से नहीं बनेगा कंस शब्द। अत्र तु एते भवन्ति खलु, एते सन्ति अत्र। औणादिकप्रत्ययः एव अस्ति प्रायः अत्र। कम् इति शब्दात् सप्रत्ययः कं सः। कंस्ते शास्ति, कं धातुरेव स्वीकृतः अस्ति कल्पद्रुमे। कंस्ते अर्थात् शास्ति शत्रून् कंसः इति अस्ति। न एतत् सूत्रं न, एतद् वयम् अन्यथा कम् इति स्मृत्वा किञ्चित् स्मृतं, परन्तु अत्र अन्यथा स्मरणं जातं मया। तर्हि कं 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 कश्चन धातुः तु नास्ति खलु। कं तु इति शब्दस्वरूपम् अस्ति जलार्थे। पश्यामः एकवारं। कम्, अच्छा, कमु धातु वा, कमुकान्त्यर्थकौ वा। तथा चेत् तर्हि तु कल्पद्रुमे कं धातोः सप्रत्ययः उक्तः अस्ति। सः केन इति तु द्रष्टव्यं। प्राय औणादिकः एव स्यात्। मकारस्य अनुस्वारे सति कंसः इति जायते। कंसः पात्र विशेषः अपि भवति। हिंदी में बोलते हैं कटोरी, उसको कटोरी को भी कंस कहते हैं। प्राणी विशेषे तो कृष्ण से मातुलः प्रसिद्धः। तस्य आरातिः। तर्हि आराति इति शब्दे अपि आङ् उपसर्गपूर्वकः रा धातुः भवति, ततः क्तिन् प्रत्ययः कृतः भवति। क्तिच् स्यात्, क्तिन् तु न स्यात्। क्तिन्नन्तः तु स्त्रियामेव भवति। क्तिच्क्तौ च संज्ञायाम् इति अस्ति एकं सूत्रम्। अग्रे आगच्छेत् पृथक्तया तदा विस्तरेण चर्चिष्यते। अतः आराति शब्दः एवं सिद्धः भवति। समीचीनम्। आराति नाम शत्रुः। अग्रे किमस्ति? अधोक्षजः। अधोक्षज शब्दविषये किं कथयति पश्यन्तु। अधः कृतम् अक्षजम्। अक्षजं किं भवति? ऐन्द्रियकं ज्ञानं येन, नाम येन अक्षं भवति इन्द्रियम्। इन्द्रियात् जायते यत् ज्ञानम् अथवा इन्द्रियेण जायते यत् ज्ञानं तद् अक्षजम् इत्युच्यते। अधः भगवद्गीतायाम् आगच्छति खलु महोदय, अधोक्षजः इति।
हाँ हाँ भगवद्गीतायां। आगच्छति अधोक्षज इति प्रसिद्धशब्दः। तर्हि अधः कृतम् अक्षजम्, अक्षजं नाम ऐन्द्रियकं ज्ञानम्, अक्षं नाम इन्द्रियम्, अक्षात् जातम् अक्षजम् इति एका व्युत्पत्तिः उच्यते। अधोक्षाणाम् ಆಗೋಯ್ತಾ? अर्थात जितेन्द्रियाणां। ಗೊತ್ತಾಯ್ತಾ ಯಾವ್ಯಾವ ತರ್ಬೇಕು ಅಂತ? ಗೊತ್ತಾಯ್ತು ಮೈಸೂರು ಸಿಲ್ಕ್ ಗೊತ್ತಾಯ್ತು, ಒಂದು ಇದೊಂದು म्यूट् करोमि भवतीं तिष्ठतु। अस्तु अग्रे शृणोतु। अधोक्षाणाम् अर्थात जितेन्द्रियाणां जायते प्रत्यक्षो भवति वा? कः सः? विष्णुः, अतः सः अधोक्षजः अस्ति। पश्यन्तु, एकप्रकारेण व्युत्पत्तिः का उक्ता? अधः कृतम् अक्षजम् ऐन्द्रियकं ज्ञानं। कोऽर्थः? नाम प्रथमां व्युत्पत्तिमेव सम्यक्तया आदौ विचारयामः। अर्थः कः? अधः कृतं नाम कोऽर्थः? नाम इन्द्रियं ज्ञानं यदस्ति तत्सर्वं तस्य अधीने अस्ति। इन्द्रियं ज्ञानम् अस्मासु अपि बहुविधं भवति, परन्तु अस्माकं कदाचित् तत् अधीने न भवति। बहु किमपि इन्द्रियगतं ज्ञानं भवति यत् अस्माकं परिचयः एव न भवति, यद् वयं एभिः इन्द्रियैः यस्य ज्ञानं वयं प्राप्तुं शक्नुमः। एवं खलु? अतः तादृशम् इन्द्रियं ज्ञानं येन अधः कृतं, नाम स्वनियन्त्रणे कृतम् अस्ति। नाम इन्द्रियज्ञानम् अधः अस्ति, सः उपरि अस्ति। इन्द्रियज्ञानादपि ऊर्ध्वम् अस्ति सः, अतः सः अधोक्षज। अधस्, अधः इति अव्ययम् अस्ति, सकारान्तम्। अधस् प्लस् अक्षजम्, ततः सकारस्य रुत्वं भवति अधरु अक्षज। रु एतस्य अतोरोरप्लुतादप्लुत इत्यनेन उत्वं भवति अध उ अक्षज। गुणः भवति आदगुणः इत्यनेन अधो अक्षज। एङि पररूपम् इत्यनेन पररूपं भवति अधोक्षज। एङः पदान्तात् अति इत्यनेन पररूपं भवति अधोक्षज। पुनः अक्ष इति उपपदे सति जनधातौ डप् प्रत्ययं कृत्वा जनेर्डः, सप्तम्यां जनेर्डः अथवा योगविभागेनापि डप् प्रत्ययान्ते सति अक्षजशब्दः अपि सिद्धः भवति। अपरा व्युत्पत्तिः का उक्ता? अधोक्षाणाम् अर्थात जितेन्द्रियाणाम् अधः कृतम् अक्षजं नाम इन्द्रियज्ञानं यैः, ते जितेन्द्रियाः भवन्ति। इन्द्रियज्ञानम् अत्र इन्द्रियस्य ज्ञानं नाम विषयः। नेत्रेन्द्रियमस्ति, नेत्रेन्द्रियस्य विषयः कः? रूपं, त्वगिन्द्रियम् अस्ति। तत्तद् विषयं प्रति इन्द्रियस्य आसक्तिविशेषः अपि अत्र अक्षजशब्देन वक्तुं शक्यते। तत् अधः कृतम् अस्ति, नाम तत्र नियन्त्रणम् अस्ति यस्य, सः। अतः तादृश अधोक्षजानां प्रत्यक्षः भवति यः, सः अधोक्षजः। अधोक्षाणां जायते, कथं न पश्यन्तु, अधोक्षाः के सन्ति? जितेन्द्रियाः। अधोक्षाणां जितेन्द्रियाणां जायते अर्थात् प्रत्यक्षः भवति, कः? यः, सः विष्णुः, सः अधोक्षजः। एवं चेत् अधोक्षज अधोक्ष इति उपपदे सति जनधातोः डप् प्रत्यये अधोक्षजशब्दः सिद्धः भविष्यति। डः एतस्य डकारस्य इति संज्ञया टेः इत्यनेन लोपादिकं कृत्वा अधोक्षजशब्दः सिद्धः भवति। तृतीयापि व्युत्पत्तियुक्ता अस्ति, अधः अक्षजं ज्ञानं यस्य। तद् प्रथमया एतया च व्युत्पत्त्या समानता अस्ति। नाम ज्ञानम् अक्षजं नाम इन्द्रियजन्यज्ञानं यस्य अधः अस्ति, नाम तद् ज्ञानम् अधः अस्ति, सः उपरि अस्ति। तस्य तादृश इन्द्रियजन्यज्ञाने अपि स्वामित्वम् अस्ति इति भावः। तादृशः अधोक्षजः एषः विष्णुः भवति इत्यर्थः। अग्रे पश्यामः। एतत् जातम्, एतदपि समापयामः एव। महोदय क्षम्यताम्। आम्। प्रथमे समासे द्वितीयसमासे को भेदः? अत्र एकक्षणं दर्शय।
किमुक्तम्? अधः अधः कृतम् कृतम् अक्षजम् हा अक्षजम् बहुरीः। ओ प्रथमः ऐन्द्रकं बहुरीः। ज्ञानं तेन अस्तु अस्तु अधः कृतम् अक्षरम् अधोक्षाणां जायते। अस्तु एष ऐन्द्रिकम् उपपदः, उपपदतत्पुरुषः। यतः अधोक्षज इति उपपदे सति धातोड्डः प्रत्ययः भविष्यति, अतः उपपदतत्पुरुषः द्वितीयम् द्वितीयम्। अस्तु उपपदतत्पुरुषः अधः अस्तु अक्षजं ज्ञानं यस्य। तत्र तु बहुव्रीहिः अत्रापि अस्ति बहुरीहिरेव। हा तत्र प्रथमः तृतीयः तत्र भेदः अस्ति वा तत्र बहुव्रीहि एव सदा अजम् आम्, किमुक्तं अतः प्रथमे पश्यन्तु। अक्षजं ज्ञानम् इति अधः उक्तं कृतम् अक्षजम् अर्थात् ऐन्द्रियं ज्ञानम्। हम्म। अधः अक्षजं ज्ञानं यस्य। किञ्चित् तत्र येन सह इति उक्तम् अत्र यस्य इति उक्तं तदेव भेदः इति न न वक्तुं अस्ति तु बहुव्रीहिरेव, परन्तु बहुव्रीहिः अपि क्वचित् उत्तरपदलोपः भवति। ओ एवम् अत्र अस्तु कृतम् इति उत्तरपदस्य लोपः अवगन्तव्यः। अधः कृतम् इति यथा अस्तु अविद्यमानः पुत्रः यस्य सत्यं सः अपुत्रः, तत्र विद्यमानशब्दस्य लोपः उत्तरपदलोपः लोपः भवति। उत्तरपद लोपः नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः इति अस्ति वार्तिकम् अनेकमनेपदार्थे इत्यत्र अस्तु तेन भवति। अतः तत्र अस्तु द्विविधा बहुव्रीहिरेव द्विविधा बहुव्रीहिरेव। वक्तुं शक्नुमः तत्र बहुव्रीहिसमास द्वयोः अपि समानार्थको व्यवस्थः किल महान् भेदः न जायते। हम्म। बहुव्रीहिरेव, एकत्र उत्तरपदलोपः, एकत्र साक्षात् बहुव्रीहिः हा अस्तु तदेव मम हा, विवक्षा आसीत् अस्तु अस्तु धन्यवादः इत्यस्ति। तर्हि अग्रिमं श्लोकार्धमपि पश्यामः अथवा पर्याप्तमद्य? विश्वम्भरः अथवा इतः किं वदन्ति, पठनीयमग्रे? अग्रिमकक्षायां पठामः महोदय एकं श्लोकम् अस्तु, तर्हि एतावदेव पर्याप्तम्। तर्हि एतं श्लोकम् अग्रिमं च श्लोकम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठम् आदाय कश्चन प्रश्नः यदि भवतां पृच्छन्तु। समूहे कोऽपि प्रश्नः अस्ति वा पश्यामि। रजनीश महोदयस्य प्रश्नः अस्ति महोदय पश्यामि। उपेन्द्रः उप इति सामीप्यार्थे उपगतः कुगतिप्रादित्येन प्रातिसमासः कृतः। उप इति सामीप्यार्थे उपकृष्णम् इति अव्ययभावसमासं कृत्वा तत्र तु अव्ययभावसमासः। अस्तु, कुत्र विभावः करणीयः, प्रयोगमाश्रित्य निर्णयः भवेत् वा अन्यः कश्चन बिन्दुः चिन्तनीयः स्पष्टः। अत्र प्रयोगानुसारमेव भवति। इदानीं यदि प्रथमः उपायः तु एषः, यदि तत्र विसर्गः श्रूयमाणः अस्ति यथा उपगतः, तर्हि निश्चयेन तत्र अव्ययीभावसमासः नास्ति इति तु स्पष्टता भवति। कुतः? अव्ययीभावसमासः सर्वदा नपुंसकलिङ्गे भवति, अव्ययञ्च भवति। अतः तत्र निश्चयेन अवगन्तुं शक्यते अत्र अव्ययीभावसमासः नास्ति। पूर्वस्मिन् कक्षायां भवता उक्तं प्रायः विजयलक्ष्मी भगिनी पृष्टवती इति प्रायः अव्ययभावसमासः नास्ति अव्ययं नास्ति इति अव्ययभावः नास्ति। अपि च अत्र उपगतः कोऽर्थः? उपगतः इत्यस्य उपगतः इन्द्रम् इति उपेन्द्रः, एवं खलु? अत्र उत्तरपदप्राधान्यमस्ति। कः सन्देशः? संक्षेप अद्य पाठ वक्तुं किं वक्तुम् इच्छति सुब्बलक्ष्मी जी? अद्यतन पाठः संक्षेप वक्तुं शक्नोति वा? नाम नाम पाठस्य अधुना समाप्तिः भवतु इति अर्थो वा? न वा? न न पाठस्य समाप्तिः भवतु झटिति इति विवक्षा वा, अथवा का संक्षेपः नाम कस्य संक्षेपः विवक्षितः, पाठस्य वा? पाठस्य बस् अधुनैव समाप्यते, अचिरेण उपसंह्रियते, तस्य प्रश्नानां विचारः क्रियते,
अद्य तु एकः एव श्लोकः पठितः, झटिति समाप्यते। हा, तत्र किमस्ति, उपेन्द्रः इत्यत्र तत्पुरुषः खलु। इदानीं प्रसङ्गानुरोधेन अत्र तत्पुरुषः आश्रीयते चेत् तत्पुरुषे उत्तरप्रायेण पदार्थप्राधान्यं भवति, एवं खलु। अव्ययीभावे तु प्राधान्यं भवति। पूर्वपदप्राधान्यं चेत् तर्हि अव्ययीभावः यदि स्यात् तर्हि इन्द्रस्य समीपम् उपेन्द्रम् इति स्यात्, नपुंसकलिङ्गे स्यात्। तस्य च अर्थः विष्णुः इति न स्यात्, परन्तु कः अर्थः स्यात्, सामीप्यं, तस्य समीपे इत्यर्थः स्यात्। यत् पूर्वपदं किमस्ति, उप, तस्य अर्थप्राधान्यं भवति अव्ययीभावसमासे। तत्पुरुषे तु उत्तरपदार्थप्राधान्यं भवति। अतः प्रकृते इन्द्रस्य समीपं यः उपगतः सः कश्चन विष्णुः इति तत्र लक्ष्यते इति अत्र आभिः युक्तिभिः ज्ञातव्यं, यत् कुत्र अविभावः कुत्र च तत्पुरुषः इति। अस्तु, अग्रिमपाठे इतोपि चर्चां करिष्यामः। अन्यः कोऽपि प्रश्नः? तर्हि मङ्गलाचरणं कुर्मः, अद्यतनपाठम् उपसंहृतिं नयामः। अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्य अनघा गुणा सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमवर्गस्य 20तमः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः।